निनादय नवीनामये वाणी वीणां मृदुं गाय गीतिं ललितनीतिलीनां मधुरमञ्जरी पिञ्जरीभूतमालाः वसन्ते लसन्तीह सरसा रसाळाः कलापाः ललितकोकिला काकळीनाम् वहति मन्दं मन्दं सनीरे समीरे कलिन्दात्मजायाः सवानीरतीरे नतां पङ्क्तिमालोक्य मधुमाधवीनां निनादय नवीनामये वाणि वीणाम् ललितपल्लवे पादपे पुष्पपुञ्जे मलयमारुतोच्छुम्बिते मञ्जुकुञ्जे स्वनन्दीं तदिं प्रेक्ष्य मलिनामलीनां निनादय नवीनामये वाणि वीणाम् लतानां नितान्तं सुमं शान्तशीलं चलेदुच्चलेत्कान्तसलिलं सलीलं तवाकर्ण्यवीणामदीनां नदीनां निनादय नवीनामये वाणि वीणाम्।